नमस्कारः। लोकसभा टीवीतः प्रसूनः अस्मि। भवन्तः सर्वे पश्यन्ति अस्माकं कार्यक्रमं लसतु संस्कृतं विश्वपोषकम्। मम नाम प्रसूनः। भवतः नाम किम्? मम नाम श्रीशः, अहम् अभियन्ता। इतः एव संस्कृतभारती आरब्धा। संस्कृतभारत्याः संगठनस्य महामन्त्रिणः श्रीमान् श्रीशदेव पुजारी महोदयेन सह अहं सम्भाषणं करोमि। वदतु महोदय। एतत् सम्मेलनम् ऐतिहासिकं सम्मेलनम् अस्ति। तत्र विद्वांसः, सामान्याः, संस्कृतशिक्षकाः, प्राध्यापकाः, गृहिण्यः, अभियन्तारः, अधिवक्तारः इति भिन्नभिन्नप्रकारकाः जनाः अपि सम्मिलिताः सन्ति, किन्तु सर्वेषां समाना भाषा वर्तते। अतः कदापि भाषा समस्या अत्र न अनुभूता। तमिळ वा भवतु वा पंजाबी वा भवतु, सा असमी वा भवतु वा गुर्जर प्रान्तीयः वा भवतु, समेषां भाषा संस्कृतमेव अस्ति। अतः परस्पर संवादः संस्कृतेन एव भवति। अस्तु महोदय, बहु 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 धन्यवादः भवतः। देहल्याः छतरपुरे आयोजिते विश्व संस्कृत सम्मेलने 4,000 संस्कृतभाषिणः जनाः आगतवन्तः। संस्कृतभारत्याः अध्यक्षः संघटनस्य योजनां रचनां प्रति वदति। संघटनस्य कार्यं मूलतः द्विविधम्। एकं तु संस्कृतस्य सरलसंस्कृतस्य पुनः मानकसंस्कृतस्य व्यवहारं कृत्वा समाजे चित्रस्य परिवर्तनं कर्तुं ये कार्यकर्तारः अपेक्षिताः तेषां सृष्टिः, तेषां पोषणं, तेषां रक्षणं, संवर्धनम् एकं कार्यं। द्वितीयं, संस्कृतभाषायां यानि शास्त्राणि सन्ति, यद् विज्ञानमस्ति, ज्ञानमस्ति, तेषां पोषणं, तत् पोषणे ये रताः सन्ति विद्वांसः, विदुष्यः अखिलभारते अखिलविश्वस्मिन्, तेषां संवर्धनं, तेषां पोषणं, तेषाम् आरक्षणं, पुनः नवीनसोपाननिर्माणं। ये नवीनाः छात्राः आगच्छन्ति तेषाम् इदानीं मनसि विश्वासः स्यात्, अहम् उत्तमं कार्यं करोमि, अहं सम्यक् कार्यं करोमि, शास्त्रं पठामि चेत् शास्त्रस्य आवश्यकता अस्ति, तेषामेव पोषणं। संस्कृतभारत्याः प्रथमकार्यालयः अक्षरं बेङ्गलूरुनगरे अस्ति। तत्र पूर्णकालिकजनाः आगत्य प्रशिक्षण आदि प्राप्नुवन्ति। ततः पूर्णकालिककार्यकर्त्री सुभा अत्र अस्ति, मया सह सम्भाषणं करोति। वदतु संस्कृतभारत्याः अक्षरस्य आरम्भिकयात्रा। संस्कृतभारत्याः आरम्भः अक्षरे एव अभवत्। अक्षरं प्रथमं हिन्दूसेवाप्रतिष्ठानस्य एकविभागत्वेन आसीत्। तदा कार्यं 81-90 वर्षे 1981 मध्ये संस्कृतविभागस्य कार्यस्य आरम्भः अभवत्। अनन्तरं संस्कृतभारती इति भारते सर्वत्रापि एतस्य शाखाः यदा आरब्धाः संस्कृतभारती इति पृथक् संस्था अभवत्। तस्य मुख्यकार्यालयः अस्ति अक्षरम्। एषा संस्था बेङ्गलूरुनगरे एव आरब्धा। अनन्तरं भारतदेशे सर्वत्र अन्यदेशेषु अपि कार्यस्य आरम्भः अभवत्। इदानीं यद्यपि नवदेहल्यां मुख्यकार्यालयः इति अस्ति। संस्कृतभारत्या अद्यपर्यन्तं साहित्यक्षेत्रे 250 ग्रन्थाः प्रकाशिताः। येषु ग्रन्थेषु अत्यन्तं प्रसिद्धम् अस्ति कथासाहित्यं, सम्भाषणसाहित्यं, व्याकरणविभागः, एवमेव कोशविभागः, बालानां कृते बालसाहित्यं। विकिपीडिया इदानीं संस्कृतेन अपि अस्ति। विश्वे 300 भाषासु विकिपीडिया अस्ति। किमर्थम् अस्माकं संस्कृते न भवेत्? संस्कृते अपि भवेत्। यतोहि संस्कृतं न केवलं प्राचीनभाषा, आधुनिकभाषा अपि। आधुनिकभाषा चेत् आधुनिक उपकरणैः, लैपटॉप सदृशैः, मोबाइल सदृशैः, अन्तर्जाले सर्वः अपि विषयः लभ्यः स्यात्। एतदर्थं विकिपीडिया संस्कृतेन अपि इदानीम् अस्ति। संस्कृतभारती पक्षतः विश्वसम्मेलनम् अत्र देहलीनगरे आयोज्यमानमस्ति। तदङ्गतया एषा विशालप्रदर्शिनी
प्रज्ञानम् इति नाम्ना अपि आयोज्यमाना अस्ति। एतस्याः प्रदर्शिन्याः बहवः उपविभागाः सन्ति। तत्र एकः उपविभागः अस्ति सैन्स् इन् संस्कृत। एतद् घटमस्ति। एतद् घटः ज्ञानस्य कुम्भः, अमृतकुम्भः, जलस्य कुम्भः, जलस्य आधानस्य एषः पात्रः अस्ति। अस्मिन्नेव जलस्य आधानं भवति। जनाः तस्य स्वस्य क्षुधां पूर्तिं, प्यासपूर्तिं सर्वमेव कुर्वन्ति स्म। वस्तूनि सन्ति अत्र। अन्यवस्तूनि नाम सन्ति। किम्? अन्यानि वस्तूनि सन्ति अपि। अत्र एषः चालनी अस्ति। महोदय, एतं मश्रूम् एव वदन्ति जनाः, परन्तु एतस्य नाम छत्राकं बहु पुरातनम् अस्ति। नूतनतया जनाः पश्यन्ति। इतोपि यत् वयं दैनन्दिनोपयोगीनि वस्तूनि या शाकानि वयं गृहे तद् निर्मयामः, सर्वासामपि नामानि अत्र लेखितानि। सर्वमत्र छात्राकमस्ति, मेथिका अस्ति, मधुकर्कटी, अलाबुः, हरितपलाङ्गुः सर्वम् अत्र अस्ति। अहं प्रातः उत्थाय चतुर्वादन आरभ्य एव जलं पश्यामि कुत्र अस्ति कुत्र नास्ति। पुनश्च महिला स्नानागारे गत्वा पश्यामि। एतत् सर्वं किं दृष्टवती? अत्र आगत्य बहुविधं सर्वं दृष्ट्वा प्रदर्शिनी अस्ति। भिन्नक्षेत्रस्य प्रदर्शिनी अस्ति, प्रान्तस्य अस्ति। भवान् शिरसि किं धारितवान्? अहं शिरसि पगडी धारितवान्। एतत् राजस्थानस्य प्रधानप्रतिष्ठा वर्तते। एतेन किं भवति, यस्य गौरवम् अनुभवन्ति राजस्थानीजनाः। आं, संस्कृतमपि गौरवं। तर्हि उभयः यत्र मेलनम् अस्ति तत् मम अपि गौरवं, देशस्य अपि गौरवम्, अस्माकं संस्कृते अपि गौरवं, संस्कृतभाषायाः अपि गौरवं वर्तते एव। विश्वसंस्कृतसम्मेलने संस्कृतभारत्याः सङ्गठनमन्त्रिणः दिनेश कामत महोदयाः छतरपुरमन्दिरस्य निर्माणस्य प्रति एकं महत्त्वपूर्णं दृष्टान्तम् उक्तवन्तः। अत्र एकः कर्णाटकस्य एककेन्द्रमस्ति, गुल्बर्गा, इदानीं कलबुर्गी इति जातं। तत्र कोऽपि एकः बालकः, तस्य मातापितरौ लघुवयसि दिवङ्गतौ, अनाथबालकः, किं जातं न जाने, सः कुत्रापि गत्वा उपविष्टवान्। तपःशक्तिः प्राप्ता। ततः उत्तरभारतं प्रति आगतवान्। देहल्यां यत्र कुत्रापि उपविष्टः तत्र मन्दिरं जातम्। एवं द्वित्रिस्थानेषु मन्दिराणि जातानि। सः आगत्य अत्र अस्मिन् क्षेत्रे, कात्यायिनी क्षेत्रे उपविष्टवान्। नागपालमहोदयः अत्र तपःशक्तिः एवम् उद्भूता। सः यद् उक्तवान् तद् जातम्। अत्र कात्यायिनी मन्दिरं भवतु, अत्र धर्मशाला भवतु, अत्र बृहत् मण्डपं भवतु। सः यद् उक्तवान् तद् जनाः अनुसृतवन्तः। सः किमपि अधिकं न पठितवान् आसीत्। तस्य भाषा एव भिन्ना आसीत्। किन्तु सः यद्यद् उक्तवान् तत् सर्वं जातम्। इदानीं वयं पश्यन्तः स्मः, अत्र एका प्राचीनशैल्या आधुनिकसृष्टिः दृश्यते। दृष्टान्तस्य आशयः अस्ति यत् सर्वदा लक्ष्यस्य प्रति समर्पणम् आवश्यकम्। अहं ग्रामीणः अस्मि, अहं न्यूनं पठितवान् अस्मि, अहं किमपि न जानामि, मयि किमपि नास्ति इति चिन्तयति चेत् भवती किमपि न भवति। अहं ब्रह्मास्मि इति चिन्तयति चेत् किं न शक्यते। विश्वसंस्कृतसम्मेलने नानादेशतः जनाः आगतवन्तः। मया सह इदानीं सुयशमहोदयः अस्ति। सः इण्डोनेशिया देशतः अत्र आगतवान्। नमो नमः सर्वेभ्यः। मम नाम सुयशः। अहम् इण्डोनेशिया देशतः आगतवान्। अत्र तु 12 जनाः आगतवन्तः मित्रैः सह।
वयं तत्र इदानीं संस्कृतकार्यमपि चलत् अस्ति तत्र जनाः प्रायः सहस्रजनाः संस्कृतं पठन्ति इदानीं 6 जनाः अपि संस्कृतं वक्तुं शक्नुवन्ति इति महोदय। भवान् इदानीं किं करोति पठति वा कार्यं करोति इदानीं सम्पूर्णं मम कार्यं पूर्णकालिका अस्मि अतः सम्पूर्णं संस्कृतकार्यमेव पश्यामि। संस्कृत विश्व सम्मेलने इण्डोनेशियातः 12 जनाः आगतवन्तः इदानीं अहं सम्भाषणं करोमि। भवत्याः नाम किं? मम नाम स्वार्तिनी। भवती कदा संस्कृत पठितवती? प्रायः वर्षद्वयम् अभवत् संस्कृतं पठितवती। वर्षद्वयं। कः पाठितवान् कथं पाठितवान् संस्कृत भारती सह भवती कथम् आगतवती? अहं विमानेन आगतवती यतः अत्र संस्कृतसम्मेलनम् अस्ति अहम् अत्र आगतवती। विश्व संस्कृत सम्मेलने विदेशतः जनाः आगतवन्तः। अत्र एकः महोदयः पोलेण्ड् देशतः आगतः। अहं तेन सह सम्भाषणं करिष्यामि। मम नाम प्रसूनः। भवतः नाम किं? मम नाम योगानन्दः। भवान् कुतः आगतवान्? मूलतः अहं पोल्स्कादेशात् अङ्ग्रजनाः पोलेण्ड् इति वदन्ति ततः आगतः। अनन्तरं काश्याम् अध्ययनं कृतवान् संस्कृतस्य। संस्कृतस्य अभ्यासं कथं कृतवान् भवान्? अहं संस्कृतस्य अभ्यासं मुख्यरूपेण मम गुरोः स्वामी योगेश्वरानन्दं महोदयस्य परश्वे तथा संस्कृतभारतीशिबिरेषु अपि कृतवान्। सार्वभौमसंस्कृतप्रचारसंस्थाने च सम्पूर्णानन्दसंस्कृतविश्वविद्यालये च कृतवान्। यथा विश्वसम्मेलने विशिष्टता अस्ति तथैव भारते अपि विशिष्टता अस्ति इति भवान् कदाचित् चिन्तितवान् वा? तत्तु सर्वदा आसीत् अस्ति किञ्चित् अद्यत्वे पश्चिमीकरणत्वात् जनाः आत्मनं विस्मरन्ति स्वसंस्कृतिं विस्मरन्तः सन्ति तद् दुःखविषयः अस्ति। परन्तु यावती संस्कृतिः इदानीम् अवशिष्टा तावती अपि पर्याप्ता अस्ति यत् पुनः भारतं विश्वगुरुरूपेण विश्वेस्मिन् तिष्ठेत्। भवतः पूर्वनाम किम् आसीत्? मम पूर्वनाम स्कर्बिमिर् रुचिन्स्की इति। इदानीं भवतः नाम किम् अभवत्? योगानन्दशास्त्री इति नाम्ना जनाः मां जानन्ति। भवान् सम्यक् सूचनां दत्तवान् अतः भवतः कृते बहु बहु धन्यवादः। धन्यवादः। विश्वसंस्कृतसम्मेलने कनाडातः वानिशा आगतवती। भवतः नाम? मम नाम वनेसा। भवती कदा संस्कृतं पठितवती? किमर्थं संस्कृतं पठितवती? कः प्रेरणां दत्तवान्? अहं 5 वर्षेभ्यः पूर्वं मम स्वाध्याय आरम्भं कृतवती कन्नडदेशे एव। तत्र संस्कृतभारत्याः द्वारा मम स्वाध्याय आरम्भं कृतवती। किमर्थम्? अतः संस्कृत देवभाषा मधुरभाषा संस्कृतिज्ञानभाषा तस्मात्। भवती किमपि मन्त्रम् अथवा श्लोकम् आदि वक्तुं शक्नोति वा? हाँ वदामि। वदतु एकम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। कनाडादेशी अन्य कोऽपि संस्कृतं पठति वा न वा? हाँ बहवः जनाः संस्कृतं पठन्ति। कन्नडदेशे टोरोण्टोनगरे कन्नडदेशे 7 नगरेषु प्रतिदिनं संस्कृतवर्गः चलति। मम नगरे मोन्ट्रियल् नगरे अस्ति तत्र एकः गणः अपि अस्ति। भवती एतत् सर्वम् उक्तवती भवत्याः कृते बहु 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 धन्यवादः। धन्यवादः। जयतु संस्कृत। जयतु संस्कृत। संस्कृत विश्वसम्मेलने बहुविधजनाः आगतवन्तः। अद्य अहं वार्ता करिष्यामि। भवत्याः नाम किम्? मम नाम ज्योति। अहम् अमरावतीतः अस्मि। महाराष्ट्रप्रान्ते विदर्भप्रान्ततः अमरावतीजनपदस्य अहं रहिवासी अस्मि। भवती संस्कृतं कथं पठितवती? संस्कृतमाध्यमेन एव पाठयामि। अहं पाठशालायां संस्कृतशिक्षिकारूपेण कार्यं करोमि। तत्र संस्कृतमाध्यमेन एव पाठयामि। भवतः परिचयं वदतु। मम नाम मित्रः। अहम् आर्यन्यविद्यालये 7म्यां कक्षायां पठामि। अहं काशीप्रान्ततः आगतवान्। इदानीं
भवान् विश्व संस्कृत सम्मेलने आगतवान्। आम्। किं दृष्टवान् अत्र? अत्र आगत्य संस्कृतस्य वातावरणं दृष्टवान्, यत् संस्कृतस्य एतावत् प्रचारः अपि अस्ति। प्रथमवारम् अहम् एतावत् प्रचारं दृष्टवान्। ब्रज प्रान्त मथुराते आगतवान्। अहं कार्यालयप्रमुखः अस्मि। कुत्र कार्यालयप्रमुखः अस्ति भवान्? अहं ब्रज प्रान्ते मथुरा। भवान् किं कार्यं करोति इदानीं? इदानीं अहं संस्कृतसमर्पणम् अस्मि। पूर्वं किं कार्यं कृतवान्? पूर्वे अहं गृहकार्यं कृतवान्। 1982 मध्ये अहं संस्कृतं पठितवान्। अनन्तरं 60-63 वर्षोपरान्त् संस्कृतं पठितवान्। इदानीं अहं संस्कृतं पूर्णरूपेण वक्तुं शक्यते। मम नाम दुर्गेशः। अहं चित्तौड प्रान्ततः अस्मि। इदानीम् अस्मिन् सम्मेलने अहं प्रान्तप्रमुखरूपेण आगतवान् अस्मि। चित्तौड विषये किं जानाति भवान्? चित्तौड महोदय वीराणां भूमिः, त्यागतपस्या बलिदानस्य भूमिः वर्तते। तत्र पन्नादायि सा अस्ति, या आसीत्, सा स्वकीय राष्ट्रस्य रक्षणाय स्वकीयपुत्रस्य अपि बलिदानं दत्तवती आसीत्। पुनश्च महाराणा प्रतापः आसीत्। महाराणा प्रतापस्य भूमिः वर्तते चित्तौडम्। और महोदय कुशलं वा? सम्यक् भवतः नाम किं? मम नाम सतीशः। भवतां नाम किं? मम नाम प्रसूनः। भवान् कुतः अत्र? अहं हरिद्वारतः उत्तराञ्चलतः। संस्कृतं वदति भवान् सम्यक् कदा पठितवान्? अहं 2010 तमे वर्षे पठितवान् अस्मि। तदा आरभ्य इदानीं पर्यन्तम् अपि कोऽपि निरन्तरं संस्कृतं वदति चेत् तेन सह निरन्तरं संस्कृतेन वार्तालापं कर्तुं शक्नोमि। अग्रे भवान् अपि संस्कृतपरिवारं सम्बन्धि किमपि विचिन्तनं करोति वा? संस्कृतकुटुम्बं स्वयमेव निर्मिष्यति। तत्कारणम् अहं संस्कृतं पठितवान् अस्मि। संस्कृतं वदामि, पठामि, पाठयामि च। विश्वसंस्कृतसम्मेलने संस्कृतपरिवारजनाः अपि आगतवन्तः। संस्कृतपरिवारस्य एका घटिका लघुबाला अत्र अस्माकं समीपे अस्ति। एकवारं तया सह सम्भाषणं कुर्मः। भवत्याः नाम किं? मम नाम तोषिता। भवत्याः मातापितरौ नाम किं? मातुः नाम किं? हिमानी। मातुः अम्बाया नाम प्रियंका। पितुः नाम? हिमांजलि। अत्र कदा आगतवती? प्रातःकाले 7 वादने। प्रातःकाले किं किं खादितवती अत्र आगत्य? भोजनं। किं भोजनम् आसीत्? पोहा, समोसा, सर्वं नाम जानाति वा? भवतः परिवारः अपि संस्कृतपरिवारः वा? सत्यं। मम सम्पूर्णपरिवारः संस्कृतपरिवारः अस्ति। ते अपि संस्कृतेन वदन्ति। एषा भवत्याः पुत्री अस्ति? सत्यम्। एषा मम पुत्री साहित्या इति नाम। एषा अपि संस्कृतमेव वदति। एतस्याः मातृभाषा अपि संस्कृतमेव अस्ति वा? सत्यम्। एतस्याः मातृभाषा संस्कृतमस्ति। अनन्तरं प्रान्तीयभाषामपि किञ्चित् वदति। अस्तु महोदय, बहु बहु धन्यवादः। धन्यवादः। विश्वसंस्कृतसम्मेलने संस्कृतपरिवारजनः अपि आगतवन्तः। मिलामः। अत्र एकः परिवारः अस्ति, संस्कृतपरिवारः। भवतः नाम? मम नाम विक्रमः। एकवारं तु भवान् उक्तवान्। छोटे भवान् वदतु, भवतः नाम? मम नाम विशिष्टः। भवान् अध्ययनं करोति वा, कार्यं करोति? स्कूलं गच्छति वा, विद्यालयं गच्छति वा, गृहे निद्रां करोति? निद्रामपि करोति। विद्यालयं न गच्छति? गच्छति। अतः एकं काव्यं श्लोकं वदतु। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। बालकद्वयं संस्कृतं वदति, अन्यभाषा अपि वदति वा न वदति अन्यभाषा अपि वदति वा न वदति अहं न जानामि, किन्तु संस्कृतं वदति। संस्कृतपरिवारस्य घटकः कथम् एतत् सर्वम् अभवत्? आम्, अस्माकं गृहे वयं मातापितरौ प्रथमं संस्कृतेनैव वदामः। आदिनं सर्वमपि सम्भाषणं संस्कृतेन भवति। तत् श्रुत्वा बालाः संस्कृतमेव वदन्ति। एतयोः बालयोः, एतेषां बालानां मातृभाषा संस्कृतम् अस्ति। गृहे क्रीडा वा, निद्रा वा, कलहः वा, कोलाहलः सर्वमपि संस्कृतेन भवति। मम नाम प्रसूनः। भवतः नाम किं? मम नाम विश्वक्सेनः। भवत्याः नाम किं? मम नाम विद्वत्सेन। किं करोति भवती इदानीम्? अहम् इदानीं 10मकक्षायां पठन्ती अस्मि। अस्तु, भवती किं करोति? अहम् इदानीम् 8म्यां पठामि। भवत्याः नाम किं? मम नाम समन्विता। भवतः नाम? मम नाम विक्रमः। संस्कृतं कथं पठितवान् भवान्? मम मातृभाषा एव संस्कृतं। भवती संस्कृतं कथं पठितवती? मम मातृभाषा अपि संस्कृतमेव। एकं श्लोकं गायति वा? आम्। वदतु।
सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। भवतः क्रीडाविधानं प्रति वदतु भवान्। अहं कबड्डी, फुट्बाल्, क्रिकेट्, वालीबाल् क्रीडा इच्छामि। अस्माकं विद्यालये वयं सर्वदापि क्रीडामः तद्। भवान् कस्यां कक्षायां पठति? अहं दशमकक्षायां पठामि। भवतः विषयः कः अस्ति? मम विषयः तथा इति किमपि नास्ति, किन्तु विद्यालये दशमकक्षायां पठितुं। भवान् किं क्रीडति? अहं पादकन्दुकं, क्रिकेट्, कबड्डी इत्यादयः। भवान् कुत्र निवसति? अहं बेङ्गलूरु मध्ये गिरिनगरम् इति तत्र वसामि। भवतः रुचिकरविषयः कः? मधुरं विषयः, मिष्टान्नं न, विषयः। विषयः इत्युक्ते पठनं, पुस्तकं पठनं। पठनं पुस्तकं अपि कथापुस्तकं पठनं। विशिष्टविषयः अस्ति वा? अहं वेदं पठन् अस्मि। भवान् कथं संस्कृतं पठितवान्? अहं बाल्ये मातृभाषा संस्कृतं तथा पठितवान्। भवती अपि बहु उत्तमं सम्भाषणं करोति, कथं पठितवती? मम मातृभाषा संस्कृतमस्ति, अतः आरम्भतः पठितवती। कथं मातृभाषा संस्कृतम् अभवत्? मम माता पिता संस्कृतमेव उक्तवन्तः, मम अपि मातृभाषा संस्कृतम् अभवत्। बहु बहु उत्तमं, बहु बहु धन्यवादः। बालानां बहु बहु धन्यवादः। संस्कृतभारते संस्कृतपरिवारस्य निर्माणम् अपि कृतवती। संस्कृतपरिवारस्य प्रथमः बालकः अस्ति उदयनः। अहं तेन सह सम्भाषणं करोमि। उदयनः, वदतु, कथं संस्कृतं ज्ञातवान्? मम मातृभाषा एव संस्कृतमस्ति। अहं गृहे वयं संस्कृतेन एव सम्भाषणं कुर्मः। अस्माकं गृहे कदापि अन्यभाषायाः उपयोगः न भवति। वयं सर्वदापि संस्कृतेन एव सम्भाषणं कुर्मः। संस्कृतं कथं भवान् ज्ञातवान्? यदि मातृभाषा अस्ति किन्तु बृहत् संस्कृतम्, उत्तमं संस्कृतं, तद् कथं ज्ञातवान् भवान्? मम मातापितरौ उभौ अपि सर्वदापि संस्कृतेन एव व्यवहारं कुरुतः। अतः मातृभाषारूपेण मया संस्कृतम् आदौ अधीतं। तदनन्तरं विद्यालयस्तरे अग्रे अग्रे शास्त्रीयरूपेणापि संस्कृतं मया अधीतमस्ति। व्याकरणशास्त्रं, न्यायशास्त्रम् इत्यादीनाम् अध्ययनम् अहं कृतवान्। भवतः मातृभाषा संस्कृतमस्ति। यदा बाल्यकाले भवान् आसन् तस्मिन् समये यदा क्रीडितुं बहिर्गच्छति तस्मिन् समये बालाः भिन्नभिन्नभाषासु सम्भाषणं करोति स्म। तस्मिन् समये भवतः विरोधाभाषा अस्ति वा न वा? भाषायाः विरोधाभाषा कदापि न भवति। संस्कृतं सर्वेषां भाषा अस्ति। अतः यदा वयं संस्कृतेन वदामः सर्वे चिन्तयन्ति अस्माकमेव भाषा अस्ति। अतः भाषायाः कदापि विरोधाभासा न भवति, किन्तु सर्वे चिन्तयन्ति भाषा अस्मदीया अस्ति, भारतीयाः वयम् इति भाषया, संस्कृतभाषया ज्ञानं ते प्राप्नुवन्ति। यः बालक सर्वप्रथम संस्कृतभाषाम् एव दृष्टवान्, पठितवान्, ज्ञातवान्, सः बालकः यदा कैरियर् प्रति विचिन्तयति तस्मिन् समये महाविद्यालये गत्वा सः कीदृशं वातावरणं पश्यति। भवान् इदानीं किं करोति? अहम् इदानीं प्रकृतं कर्नाटकसंस्कृतविश्वविद्यालये संशोधनसहायकरूपेण कार्यं करोमि। अतः एव भवतः एतावत् प्रश्नम् अस्ति, वदतु। अहं तत्र एतदहं चिन्तयामि यत् अस्माकं विश्वविद्यालये संस्कृतवातावरणं यथा स्यात् तदर्थम् अहं सर्वदा प्रयासं करोमि। सर्वैः सह सर्वदा संस्कृतेन सम्भाषणं करोमि, अन्यानपि प्रेरयामि, येन मां दृष्ट्वा अन्येपि संस्कृतेन सम्भाषणं कर्तुं शक्नुवन्ति, शास्त्राणि संस्कृतेन अध्यापयितुं शक्नुवन्ति इति तया दृष्ट्या मम प्रयत्नः भवति। अहं संस्कृतपरिवारस्य प्रथमं बालकेन सह सम्भाषणं कृतवान्। सः बहु उत्तमरीत्या उक्तवान्। अतः उदयनस्य कृते बहु बहु धन्यवादः। धन्यवादः। कामिनो नितरा धन कामना सुख वासना न च वञ्चना हृदये ऊर्जस्वला
वर्चस्वला अतिनिश्चला